नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी UDF दलस्य अधिकार आरोहणात् परं प्रथमतया रक्षपुरुष नेतृत्वे बृहत् परिवर्तनानि आयान्ति स्म। पूर्वं LDF संघेन नियुक्तः प्रधान रक्षपुरुष मेधाविनः स्वस्थानात् निष्कासिताः सन्ति। क्रमशान्ति विभागस्य ADGP स्थाने रहस्यान्वेषण मेधाविनं श्री पी विजयं महोदयं सर्वकारः नियुक्तवान् अस्ति। भूतपूर्व कर्मशान्ति विभागस्य ADGP श्री वेङ्कटेश महोदयश्च क्राइम ब्रांच मेधावी स्थाने नियुक्तवान् च। रक्षपुरुष आस्थाने ADGP श्री S श्रीजित् कारागार मेधावी स्थाने सर्वकारेण नियुक्तः च अस्ति। BV विजय भारत रेड्डी महोदयं कण्णूर नगर रक्षपुरुष कमीशनर स्थाने नियुक्तवान् अस्ति। विश्वं पुनः बृहदीं इंधन प्रतिसन्धिं कारयित्वा इरान राष्ट्रं होर्मुस् समुद्रधुनीं सम्पूर्णतया निरुन्धवत् अस्ति। सर्वेषां महानौकानां गमनागमनं निरुद्धाः एव सन्ति। यदि होर्मुस् द्वारा वस्तूनाम् आयात निर्यातं करिष्यन्ति तर्हि आक्रमणं करिष्यन्ति इति भीषणिं च इरान् सैन्यः करोति स्म। US इरान् राष्ट्रयोः मिथः आक्रमण प्रत्याक्रमण पद्धत्यः अत्यन्तं गौरवतरे सति ईदृशनिर्णयः इरान् राष्ट्रम् अकरोत्। अत्रान्तरे ओमान् समुद्रतीरे अमेरिका नाविकसेनायाः मिसैल् आक्रमणे व्रणिताः 3 भारतसैनिकाः निहताः सन्ति। धन्यवादः।